गुरुभिश्च भाषागत दोष परिष्कारेण अपशब्दादि दोष कारणेन या परिष्कृता भाषा व्यवहृता चेयं संस्कृत भाषा नामना संबोध्यते प्रशस्यते आद्रियते च विद्वांसो वै देवाः विद्वज्जन चेयं संस्कृत भाषा अतः देवभाषा देववाणी कीर्वाणवाणी इत्यादिभिः नामधेयैः प्रसिद्धा वर्तते चेयं भाषा भारतीयानां प्राणरूपिणी जीवनोन्नायिका सत्यपथ प्रदर्शिका शुद्धाचार विचार निर्मात्री लोकद्वयहित संपादिनी च भारतवर्षस्य समस्तमपि प्राचीनं वाङ्मयं संस्कृतभाषाम् आश्रित्यैव प्रतिष्ठते अखिलमपि वैदिकवाङ्मयम् अथ च रामायणं महाभारतं नीतिग्रन्थादयश्च संस्कृतभाषायाम् एवोपलभ्यन्ते न केवलम् एतदेव अपि तु व्याकरणं ज्योतिषम् आचारशास्त्रं स्मृतिशास्त्रं कोशग्रन्थाश्च संस्कृतभाषाय गौरवम् अभिवर्धयन्ति ज्ञानस्य विज्ञानस्य न तादृशं किमप्यङ्गम् यन्नैवोपलभ्यन्ते संस्कृतभाषायां भारते तु न केवलं विद्या एव अपि तु रसास्वादप्रवीणा ललिना अपि संस्कृताध्ययनं व्यदधुः श्रूयते च यत् मण्डनपण्डितभवनविषये जिज्ञासिता नार्यः एवम् ऊचुः स्वतः प्रमाणं परतः प्रमाणं कीराङ्गना यत्र गिरोगिरन्ति वारस्थनीडान् करसन्निविष्टा जानीहि तन् मण्डनमिश्रः संस्कृताध्ययनस्य प्रयोजनानि विचिन्त्यन्ते चेत् तर्हि सुकरम् एतत् वक्तुं यत् संस्कृतभाषा सुकरं वक्तुम् एतत् यत् संस्कृतभाषा देववाणी निर्माणवाणी इत्यादिभिः नाम्भिः वर्तते संस्कृते दृष्ट्या संस्कृतभाषा श्रेष्ठा प्रेष्ठा च भारतस्य तु एषा सांस्कृतिको निधिः न केवलम् एतदेव ज्ञायते अमेरिका यूरोपदेशस्थसंस्कृतिष्वपि एतस्याः अक्षयः प्रकाश्यते धन्यवादः।